ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभव्य च वैयाकरणसिद्धान्तः कौमुदीयं विरच्यते कौमुदीयं विरच्यते। एतावता अस्माभिः षष्ठीविभक्तेः सम्यक् अध्ययनं कृतं। षष्ठीविभक्तेः यानि यानि सूत्राणि अवशिष्टानि सन्ति तानि अद्य समापयामः। ततः वयं सप्तमीं विभक्तिं प्रति गमिष्यामः। षष्ठीविभक्तेः इदं सूत्रं पठितं कर्तृकर्मणोः कृति नाम कृदन्तप्रत्ययानाम् उपयोगः यदा क्रियते कृदन्तप्रत्ययैः सह अनुक्तकर्ता यः भवति अनुक्ते कर्तरि षष्ठीविभक्ति भवति, तथा च कर्मणि षष्ठीविभक्ति भवति इति तेषाम् अभिप्रायः। उदाहरणानि अपि प्रदत्तानि आसन्। कृष्णस्य कृतिः, अत्र कृतिः इति कृदन्तप्रत्ययः। कृदन्तप्रत्ययत्वात् यस्य वर्तते नाम येन निर्मितम् अस्ति तस्य षष्ठीविभक्तिं कुर्मः। कृष्णस्य, सो द क्रिएशन ऑफ कृष्ण, that way krishna padam is put into shashti vibhakti. Similarly कर्तृ इति तृजन्त प्रत्यय वर्तते। अयं प्रत्ययः तृच् प्रत्ययः अपि कृदन्त प्रकरणेषु आगच्छति, कृदन्त प्रत्ययेषु आयाति इति कृत्वा कृदन्त प्रत्ययः अस्ति, कृदन्तत्वात् तस्य षष्ठी विभक्ति भवति। तेन सह आगतं यत् पदं तस्य षष्ठी। जगतः, जगतः कर्ता, तत्र कर्मपदस्य जगत् इति कर्मपदं तस्य षष्ठी विभक्ति। इदं सर्वं पठितम् अस्माभिः। ततः अन्यानि अपि उदाहरणानि अत्र आसन्। उदाहरणार्थं भेत्ता, अगेन भेतृ त्रिजन्त प्रत्यय, तत्र भेत्ता नाम छेदनकर्ता, भेदनकर्ता इति अर्थः। पुरां भेत्ता, यः पुरं भेत्ति सः पुरां भेत्ता इन्द्रः इति वक्तुं शक्यते। तथैव अपां स्रष्टा, अपां नाम जलानां यः स्रष्टा वर्तते, स्रष्टृ इति पुनः तृजन्तप्रत्ययः। कृदन्तप्रत्ययत्वात् कर्तृकर्मणोः षष्ठी विभक्ति भवति इति कृत्वा अपाम् इति पदस्य, कर्मपदस्य तत्र षष्ठी विभक्ति कृता। तथैव भवतः आसीका अथवा आसन्दः तस्य अर्थः भवति। आसीका इति अपि कृदन्तप्रत्यय, शायिका अपि कृदन्तप्रत्यय इति कृत्वा तत्र तेन सह यः शब्दः प्रयुज्यते कर्तृवाचक भवति चेत् अनुक्ते कर्तरि तस्य षष्ठी विभक्ति, कर्मपदमस्ति चेत् तस्यापि षष्ठी विभक्ति इति अभिप्रायः। गौणकर्मणि तु अयं नियमः विकल्पेन भवति इति तेषाम् अभिप्रायः आसीत्। उदाहरणमपि प्रदत्तमासीत्। अश्वस्य नेता, अश्व इति मुख्यपदं, मुख्यकर्म, कस्य नेता? अश्वस्य नेता। गौणपदं किं? कुत्र नयति अश्वम् इति चेत् सुघ्नं नयति, सुघ्नस्य नयति। गौणकर्म ग्रामं वर्तते अथवा देशविशेषः वर्तते, सुघ्न इति देशविशेषः इति कृत्वा तत्र गौणकर्मणि विकल्पेन षष्ठी विभक्ति भवति। तेन वाक्यद्वयं कर्तुं शक्यम्। अश्वस्य नेता सुघ्नस्य नयति इति एकं वाक्यं कर्तुं शक्यते, अथवा अश्वस्य नेता सुघ्नं नयति, सुघ्नं देशं नयति इति अर्थः। कृति इति पदं किमर्थं स्थापितं? कर्तृकर्मणोः एवमेव वक्तव्यं, कर्तृकर्मणोः षष्ठी स्यात्। कृति इति पदं कृदन्तप्रत्ययाः एव स्युः इति किमर्थम् उच्यते? अयं नियमः तु कृदन्तप्रत्यये एव भविष्यति।
तद्धित प्रत्ययाः यदि आगमिष्यन्ति तदा तु अयं नियमः उपयोगी न। तत्र तद्धित प्रत्ययेषु षष्ठी विभक्ति मा भूत् इति अभिप्रायः, तेन कृतपूर्वी कथम् इति उदाहरणं प्रदत्तम्। अग्रिमं सूत्रमपि पठितमासीत्, कृत्याणां कर्तरि वा। तत्र मुख्यम् अयम् अंशः अवधेयः यत् यदा यदा कृत्यप्रत्ययानाम् उपयोगः भवति, कृत्यप्रत्ययाः के नोट् कुर्वन्तु, तव्यत्, तव्य, अनियर्, यत्, ण्यत्, क्यप्, केलिमर्, एते कृत्यप्रत्ययाः वर्तन्ते। तव्यत्तव्य समानमेव रूपं, तत्र स्वर स्वर उदात्तानुदात्तयोः व्यत्यासः भवति तावदेव। अन्यथा तव्यत् तथा तव्य उभावपि प्रत्ययौ समानौ, तव्यत् तव्य, तव्य तव्य अवशिष्यते। अनियर्, यत्, ण्यत्, क्यप् एंड केलिमर्, दीज आर कृदंत कृत्य प्रत्ययाः। ओके, कृत्य प्रत्ययाः। यदा यदा कृत्य प्रत्ययानाम् उपयोगः भवति तदा षष्ठी विकल्पेन भवति। कर्तरि षष्ठी, अनुक्ते कर्तरि षष्ठी विकल्पेन भवति इति अभिप्रायः। उदाहरणं किम् आसीत्? एकं प्रसिद्धम् उदाहरणं भवतां सकाशे अहं स्थापयामि। सेव्यः, सेव्यः हरिः, हरिः सेव्यः नाम यदा यदा तव्यत् प्रत्ययः उपयुज्यते तदा तदा सेवितव्यः, सेव्यः, यत् प्रत्यय यदा यदा उपयुज्यते, सेवनीयः, अनियर् प्रत्यय यदा यदा उपयुज्यते तदा तदा किं भवति? तत्र कर्ता यः भवति, अनुक्तकर्ता, तस्य तृतीया विभक्तिः भवति। कर्तरि तृतीया विभक्ति। उदाहरणं वदामि, मया हरिः सेव्यः। अत्र मया इति अनुक्तकर्ता आसीत् इति कृत्वा तृतीया। कर्मणि स्ट्रक्चर यू हैव टू रिमेंबर, कर्ता विल बी पुट इनटू तृतीया विभक्ति, कर्म विल बी in first, and then according to karma kriya with that pratyay will be put. If there is a harihi, we would say sevyah. If there is a lakshmihi, then we will say lakshmihi sevya, mitram sevyam. So it will change according to karma, and karta always will be anukta, and anukta kartari tritiya vibhakti iti niyamah asit. So whenever you find, samanya niyam is that, but here they say कृत्यानां कर्तरि वा विकल्पेन भवति। किं विकल्पेन भवति? यः अनुक्तकर्ता अस्ति खलु, यस्य तृतीया वयं कुर्मः, तस्य षष्ठी विकल्पेन भवति। तेन किं भवति? उदाहरणं, मया हरिः सेव्यः इति सामान्यवाक्यं, यदा षष्ठी क्रियते चेत् मम हरिः सेव्यः इति द्वितीयं वाक्यम्। इममेव स्मरन्तु, तावदेव पर्याप्तम् अत्र। एतत् सर्वं जातम्। अग्रे सरामि। यदि संशयाः प्रश्नाः सन्ति चेत् पृच्छन्तु, नो चेत् अहम् अग्रिमं सूत्रं प्रति गच्छामि अधुना। एकैकं वाक्यं वदति, स्पष्टता भविष्यति। I have one question. Can you please give example of kyap and kelimar? Because never heard. Kelimar pratyay. Okay, till that you make 4 sentences, 1, 2, 3, 4. Then I will explain kyap pratyay also. Kelimar, kelimar pachelimaha, mashaha, अथवा ओदनाः. That is kelimar pratyay. You are asking about kyap and which pratyay? हाँ, I will explain that. Just make sentences. Tavyat, right? Tavyat.
छात्राः श्लोकं छात्राः श्लोकं श्रवणीयाः. What mistake you have to remember karmani structure. How to make karmani छात्रेण श्लोकः श्रवणीयः श्लोकः श्रवणीयः समीचीनं. तत्र अधुना छात्रेण इति उक्तं, विकल्पेन किं भवितुमर्हति? षष्ठी छात्रेण भवत् उपयुक्तम् आसीत्. एकवचनं क्रियते चेत् छात्रस्य श्लोकः श्रवणीयः समीचीनं. वदन्तु, अन्यापि एकमेकं वदन्तु. वदन्तु शीघ्रं शीघ्रं. पुत्रेण धनं दातव्यं, पुत्रस्य धनं गुरुणा ज्ञानं बोद्धव्यं. गुरुणा ज्ञानं बोद्धव्यम्. ओके. शिक्षकेन पाठं पाठव्यं. शिक्षकेन पाठः पाठनीयः. शिक्षकस्य पाठः पाठनीयः इति अपि कर्तुं शक्यते. अस्तु. दशरथेन पायसपात्रं ग्राह्यम्. पुनः वदतु. दशरथेन पायसपात्रं ग्राह्यम्. दशरथस्य पायसपात्रं ग्राह्यम्. Now you were asking regarding yat pratyay, right? यत् प्रत्ययस्य द्वित्राणि उदाहरणानि भवति. लिखतु. प्रथमं यत् प्रत्ययं वदामि. लिखन्तु. यत् खलु यदि देयं गेयं नेयं चेयं पेयं. गै इति धातोः यत् प्रत्यय क्रियते चेत् गेयम् इति रूपं भवति. गेयं चिनोति चेयं, जी जयति जेयं, नि नयति नेयं, मया गीतं गेयं, मया गीतानि गेयानि. ओके. यत् प्रत्यय. यत् प्रत्ययस्य अभूत्. अतः क्यप् प्रत्ययस्य अधुना वदामि. क्यप् प्रत्ययस्य इत्यः अथवा स्तुत्यः इति क्यप् प्रत्ययस्य उदाहरणमस्ति. इण्गतौ धातौ ततः क्यप् प्रत्यय क्रियते चेत् इत्यः इति अवशिष्यते. स्तुत्यः मया देवः स्तुत्यः. सः स्तुत्यः व्यक्तिः अस्ति इति. इतोपि किं भवत्या पृष्टमासीत्?
केलिमर् said केलिमर् अच्छा, केलिमर् इत्यस्य पचेलिमा इति उदाहरणम्। ओके पचेलिमाः तस्य अर्थः समानमेव, सर्वेषाम् अर्थः समानमेव। कर्तुं योग्यम् इति अर्थः, पचितुं योग्यं पचेलिमाः। पचितुं पक्तुं योग्याः, क्षम्यतां, नाट् पचितुं, पक्तुं योग्याः पचेलिमाः माषाः। पचेलिमाः तण्डुलाः इति वक्तुं शक्यं। जो पकाने के लिए योग्य है उनको बोलेंगे पचेलिमा। तुम योग्याः पचेलिमाः, इनका केलिमर प्रत्यय बहुत रेयरली यूज होता है, उसके 2-3 ही उदाहरण। बिधेलिमाः। अच्छा, मैंने कभी सुना नहीं था ये हम। नहीं, अभी जितना पढ़े उसमें कभी सुना नहीं था ये प्रत्यय के बारे। हाँ, ये बहुत रेयरली सुनाई पड़ता है। तो बिधेलिमाः, बिधेलिमानि काष्ठानि, बिधेलिमं काष्ठम, जो छेद करने, भेदने के लिए जो योग्य है, तोड़ने के लिए जो योग्य है, उसको बोलते हैं बिधेलिमा। हाँ, बिधेलिमा वृक्षा। हाँ, बहुत सरल वृक्ष है जिनका यूज हम अच्छी तरह से कर सकते हैं, तो हम बोल सकते हैं बिधेलिमा वृक्षा। हाँ, है ना, जो बहुत सीधे है, जिनसे बहुत सारे चीजें बना सकते हैं, तो वो भेदन करने योग्य है वो वृक्ष। टेढ़ा मेढ़ा वृक्ष काट करके क्या करेंगे, ऐसा भी होता है ना जी। ठीक है, इतना क्लियर। आगे वाला सूत्र पढ़े। ओके, अग्रिमं सूत्रमस्ति तुल्यार्थैरतुलोपमाभ्यां तृतीयान्यतरस्यां। तुल्यार्थैः अतुलोपमाभ्यां तृतीया अन्यतरस्याम्, अन्यतरस्यां विकल्पेन भवति। विकल्पेन कुत्र भवति उच्यते तुल्य अर्थैः योगे। तुल्य नाम समः सदृशः। तुल्य इत्यस्य अर्थः कः, समः सदृशः इति अर्थः तस्य भवति। तैः अर्थैः योगे तृतीया तथा षष्ठी भवति इत्यर्थः। किन्तु यदा तुल्यार्थः न भवति, यदा सदृशः समः इति अर्थः न भवति, तदा तु विकल्पेन रूपद्वयं न, तत्र एकमेव भवति इति अभिप्रायः। पश्यामः एकमेकम्। उदाहरणं प्रदीयते। तुल्यः सदृशः समः वा कृष्णस्य कृष्णेन वा। इमानि एव वाक्यानि त्रिधा विभक्तुं शक्यानि। कृष्णस्य तुल्यः, कृष्णस्य सदृशः, कृष्णस्य समः। Any of these word you can use, like one by one you can use. षष्ठी विभक्ति उपयोक्तुं शक्यते, अन्यथा तृतीया अपि कर्तुं शक्या। कृष्णेन तुल्यः, कृष्णेन सदृशः, कृष्णेन समः। So while making sentence you can use anything, either षष्ठी or tritiya. You can use directly tulya word or sadrusha word or samaha word, so depends upon you, right? Okay, is this clear? Sutra is very simple. Whenever you are using tulyarthaka word, tulya directly, sadrushah athva samah, then along with these words either you have to use षष्ठी विभक्ति or tritiya. विकल्पेन अस्ति चेत् भवन्तः उपयोक्तुं शक्नुमः। पितृतुल्यः, पित्रातुल्यः, पितुः तुल्यः। मात्रा सदृशः अथवा मातुः, मात्रा सदृशी, मातुः सदृशी, मातृसदृशी इति। आप तो एग्जाम्पल्स बहुत सारे बना सकते हैं अभी, ठीक है। तत्र अधुना दलकृत्यं दीयते। अत्र अतुलोपमाभ्याम् इति पदं किमर्थं स्थाप्यते? केवलम् एवं वदामः खलु, तुल्यार्थैः तृतीयान्यतरस्याम् इति एव वदामः। किमर्थम् अतुला
उपमाभ्याम् इति पदं तत्र स्थाप्यते उच्यते। यदि तत्पदं न स्थाप्यते चेत् तस्य पदस्य प्रयोजनम् एवमेव अस्ति यत् यदि शब्दः तुलनार्थक नास्ति, तुल्य इत्यस्मिन् अर्थे नास्ति चेत् तत्र तृतीया न भवति, केवल षष्ठी एव, केवला षष्ठी विभक्तिः भवति इत्यर्थः। उदाहरणं तुला उपमा वा कृष्णस्य नास्ति। इफ देयर इज नो उपमा, if there is no tula, then there won't be tritiya vibhakti. So directly they are using shashti vibhakti. See, tula krishnasya nasti, krishnasya tula nasti, krishnasya उपमा नास्ति। कृष्ण की कुछ उपमा नहीं है, मतलब तुलना ही नहीं कर सकते वहां, है ना, इस अर्थ में। ठीक है, अगला वाला सूत्र और सिंपल है। चतुर्थी चा शिष्यायुष्यमद्र भद्र कुशल सुखार्थ हितैः एतैः शब्दैः सह चतुर्थी विभक्ति अपि भवति च इति विकल्पार्थ ग्रहणम्। एतदर्थैः आशिषि आयुष्य मद्र भद्र कुशल सुखार्थ हित सुख अर्थ हित एतैः अर्थैः सह षष्ठी भवति चतुर्थी च भवति। किन्तु कस्मिन् अर्थे? आशिषि अर्थे। तेषां शब्दानाम् आशीर्वादार्थे उपयोगः स्यात्, तदा तैः शब्दैः सह चतुर्थी अपि भवति षष्ठी अपि भवति। उदाहरणं पश्यामः, ज्ञास्यते। कृष्णाय आयुष्यम। See, now आशीषी अर्थे, you have to understand this way. आशीषी अर्थ मतलब इन शब्दों का अर्थ या इन शब्दों का यूज आशीर्वाद देने के लिए किया जाना चाहिए, आशीर्वादार्थ होना चाहिए। ठीक है, ओके। तो आयुष्यम मतलब क्या? अयम कृष्णः चिरंजीवी भूयात् इति आशीर्वादः। तो वाक्य कैसे बनेगा? कृष्णस्य आयुष्यम भूयात्, कृष्णाय आयुष्यम भूयात् इति एकं वाक्यम्। अथवा कृष्णाय चिरंजीवितं भूयात्, कृष्णस्य चिरंजीवितं भूयात्, चिरंजीवितं इति एकं वाक्यम्। तथैव कृष्णस्य भद्रं, कृष्णस्य मद्रं, कृष्णस्य कुशलं, कृष्णस्य निरामयं भूयात्, कृष्णस्य सुखं भूयात्, कृष्णस्य शं भूयात्, कृष्णस्य समर्थः प्रयोजनं हितं पथ्यम इतम सर्वम भूयात् इति अर्थः। देखो कितनी तरह से आप आशीर्वाद दे सकते हो। अभी छोटे छोटे बच्चे यदि आते हैं, है ना, तो आप बोल सकते हैं तव सुखम भूयात् अथवा तुभ्यं सुखम भूयात्। एकम एकम वाक्यम वदन्तु आशीर्वादार्थक। मद्रम इत्युक्ते किं? मद्रम आशीर्वादार्थक शब्दः उपयुज्यते। मद्रम मद्र भद्र दोनों का अर्थ एक ही है। शिष्यस्य आयुष्यं भद्रं भूयात्। किम किम किम? शिष्यस्य आयुष्यं आयुष्यम भूयात्। एवं भूयात्। आयुष्यम भूयात् नाम तो दीर्घायु हो जावे, ऐसा अर्थ। भद्रम भूयात् ऐसा भी आप बोल सकते। भद्रम मतलब कल्याणम, मद्रम मतलब कल्याणम, कल्याण हो जाए ऐसे अर्थ में। वदन्तु। पुत्राय मद्रम भूयात्, पुत्रस्य पुत्रस्य मद्रम भूयात्। अर्थः समानः। षष्ठी अपि कर्तुं शक्या अथवा चतुर्थी अपि कर्तुं। वदन्तु।
Can I also सर्वेभ्यः say Mangalam instead of Madram Bhadram आमां Kushalam? मङ्गलं भूयात् एतैः अर्थैः इति उच्यते खलु। यदि तादृशः शब्दः अस्ति मङ्गलं, मंगलम कौशलेंद्राय, कौन सी विभक्ति है? चतुर्थी। हाँ, अनेन सूत्रेण भवति कौशलेंद्राय मंगलम भूयात्, है कि नहीं? मंगलम कौशलेंद्राय महनीय गुणाब्धये गुणाब्धये चक्रवर्ती तनुजाय सार्वभौमाय मंगलम। पश्यन्तु, सर्वत्र चतुर्थी एव अस्ति। सार्वभौमाय मंगलम। गुण, व्हाट वाज दैट वर्ड? मंगलम कौशलेंद्राय महनीय गुणाब्धये। गुणाब्धि, गुणाब्धि इति अब्धि इति इकारान्त शब्द, तस्य चतुर्थी विभक्ति भवति हरये। सिमिलर्ली गुणाब्धये चतुर्थी एव अस्ति, गुणाब्धये, महनीय गुणाब्धये। वाव। चक्रवर्ती तनुजाय, अयं चक्रवर्ती तनुजः आसीत् कः? भगवान् श्रीरामः। कोसल इन्द्रः, कोसल इन्द्रः नाम कोसलदेशस्य स्वामी राजा इन्द्रः इति अर्थः। कोसलेन्द्राय भगवान् श्रीरामः इति खलु, रामस्य वन्दना खलु। So how can we take it here? सर्वे भवन्तु सुखिनः now. सुखिनः, सुखम शब्दम् अस्ति खलु, सुखम, किन्तु तत्र तस्मिन् श्लोके तु तादृशं व्यवस्था न कृता। तत्र तु साक्षात् सर्वे भवन्तु सुखिनः, तत्र प्रार्थना कृता वर्तते, सर्वे भवन्तु सुखिनः। कर्तुं शक्यं सर्वेभ्यः सुखं भूयात् इति वक्तुं शक्यं। सर्वे निरामयाः, सर्वेभ्यः निरामयम्, अत्र निरामयम् इति शब्दः अपि मया स्थापितं, पश्यन्तु। कुशलं, निरामयम्, एक्स्ट्रा। चिरं, चिरं जीवितं, मद्रं भद्रं, कुशलं, निरामयं, सुखं, शम्, अर्थः, प्रयोजनं, हितं, पथ्यम् इत्यादिकं वक्तुं शक्यते। सो सर्वेभ्यः अथवा सर्वेषां निरामयं भूयात् इति वक्तुं शक्यते। That one mantra is there, no? Bhadram karnebhi shrunuyama devaha. That one we cannot use it like that, you know. That is again prarthana asti khalu. Bhadram. Can we say Bhadram karnaya karna भूयात्? हाँ, भद्रं भूयात् इति कर्णस्य भद्रम, कर्णस्य भद्रं भूयात् इति वक्तुं शक्यम्। अस्तु, अत्र अस्माभिः षष्ठी विभक्ति समाप्ता। आशिषे किं देवदत्तस्य आयुष्यम् अस्ति? सर्वत्र ग्रहणं, व्याख्यानात् सर्वत्र ग्रहणम्। ओके। मद्रभद्रयोः पर्यायत्वात् अन्यतरः न पठनीयः। नाम those madra and bhadra, these are पर्यायवाची शब्द. So either you have to use madra shabda or bhadra shabda. Don't use like simultaneously. madram bhuyat bhadram bhuyat iti न वक्तव्यम. Either you have to say madram bhuyat अथवा भद्रम भूयात। एक ही बार में एक ही कुछ होने वाला है, यद्यपि आप दोनों बोलते हो मद्रम भूयात भद्रम भूयात। सो देयर इज नो ऑप्शन अराउंड। ओके, अत्र षष्ठी विभक्तिः समाप्ता। अधुना प्रश्नोत्तरम्, अयं समयः प्रश्नोत्तराय। अर्थः कृष्णाय भूयात् अथवा अर्थः कृष्णस्य भूयात् इति वाक्यं प्रदत्तमत्र।
नाम किम् अर्थः इत्यस्य सफलता इति अर्थः। कृष्णस्य सफलता भूयात्, कृष्णस्य सफलता, कृष्ण को सफलता मिले, ऐसा अर्थ उन्होंने दिया। शम कृष्णाय भूयात् मतलब शम मतलब कल्याण, कृष्ण का कल्याण होवे। But that artha has many meanings because in different contexts we keep using in a different artha is meaning. जी, Artha is also prosperity. भूयात् इति शब्दस्य प्रयोगः यदा दृश्यते तदा ज्ञातुं शक्यते खलु अयं विध्यर्थः वर्तते इति कृत्वा। आशीषी लकारः वर्तते खलु, विधिर्लिङ् आशीषी लिङ्, सो अयम् आशीर्लिङ् वर्तते इति कृत्वा ज्ञातुं शक्यते आशीर्वादार्थे अयं शब्दः प्रयुक्तः इति, है ना। भूयात् शब्द, भूयात् ऐसा क्रियापद, यात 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 ऐसा वाला क्रियापद जहाँ भी मिले वो आशीर्वादार्थक होता है, आशीर्लिंग होता है, तो समझ सकते हैं हम, प्रयोग समझ सकते हैं। इतोपि किमपि वक्तव्यं वा, वाक्यानि रचनीयानि वा, अथवा किमपि किमपि। अधुना निमेषाः कति निमेषाः, 5 निमेषाः सन्ति। कारकप्रकरणं तु समाप्तप्रायं, केवल अधिकरणकारकम् अवशिष्टम्। अधुना किं कुर्मः, संस्कृतस्य किञ्चित् अभ्यासं कुर्मः। एकां कथाम् अहं भवते ददामि। कथा अस्ति पिपासु काकः। अधुना कश्चन आरम्भः कथायाः कुर्यात्, तस्य शनैः शनैः एकैकशः एकं वाक्यं योजनीयं, सा कथा पूरणीया। तो कथा पूर्ण करनी है, एक एक वाक्य हर एक का आना चाहिए, मतलब ऐसे धीरे धीरे स्टेप बाय स्टेप आप कथा बिल्ड करते जाओ। तो कौन करेगा शुरुआत? शारदा से, स्वरदा से शुरुआत करते हैं। शारदा माता, स्वरदा माता, हाँ जी, करो, शुरुआत करो। संस्कृते भवेत् कथा। ग्रामे एकः पिपासु काकः भवेत्। पुरा एकः पिपासु काकः आसीत्। अग्रिमं वाक्यं वक्तव्यं। कः वदति? तत् जलं शोधनार्थ इतस्तः भ्रमति। हाँ, सः जल अन्वेषार्थं शोधनार्थम् इतस्ततः भ्रमति। अस्तु, ततः किम् अभूत् वदन्तु। Can I say सा काकः, सः काकः, सः काकः नीडस्य उपरि तिष्ठति। हाँ, सः काकः नीडस्य उपरि तिष्ठति, समीचीनं। ततः काकः एकं कुम्भं पश्यति। हाँ, सः काकः एकं कुम्भं पश्यति, समीचीनं। शेषाद्रि जी। उसके पहले तथा काकः कुत्रापि जलं न प्राप्नोत्, अपश्यत्। हाँ, न प्राप्नोत्, कुत्रापि जलं न अपश्यत् अथवा न प्राप्नोति। परन्तु घटेन बहु अल्पं जलम् अस्ति। घटेन आसीत् वा घटे आसीत्? घटे। पुनः क्रमेण उच्यताम्। परन्तु घटे जलं अल्पमासीत्, अथवा घटस्य पृष्ठभागे आसीत्, अधोभागे आसीत्। शीघ्रं शीघ्रं, निमेषद्वयम् अस्ति, समापयामः।
अनन्तरं तत् काकः एकः उपायं रचति पास्ट टेन्स न आरक्षति अनन्तरं सः एकम् उपायम् अयोजयत् किम् आसीत् कः उपायः शिलाखण्डं नयेत् गृहीत्वा आनयतु कुम्भस्य क्षिपति सः कुम्भे क्षिपति सः चञ्च्वा शिलाखण्डान् उत्थापयति कुम्भमध्ये स्थापयति अनेन क्रमेण किं भवति जलम् उपरि आगच्छति शिलाखण्डैः कुम्भः पूर्णः भवति ततः जलम् उपरि आयाति यदा जलम् उपरि आयाति तदा सः किं करोति काकः जलं पिबति ततः सन्तोषं भवति सः संतोषेण डयति संतोषेण आकाशे डयते पश्यन्तु साधिता एका कथा साधु अभ्यासः एवमेव संस्कृतस्य अभ्यासः भवेत् अनन्तकथारचना इति एकः प्रसिद्धः प्रकारः अनन्तकथा नाम तत्र कथा भवेदेव इति न किमपि एकैकं वाक्यं तत्र स्थापनीयं तावदेव अन्ते गत्वा किमपि कथा भविष्यति एव इति अनन्तकथारचना एकम् अहं वदिष्यामि एकं वाक्यं किमपि अहं तस्मिन् ग्रामे गृहस्य उपरि मर्कटं दृष्टवान् ततः भवन्तः अपि